सिंह वक्षे वक्ष्ये पुरा सर्वरक्षाकरम् पुण्यम् सर्वोपद्रवनाशनम् सर्वसम्पत्करम् चैव स्वर्ग मोक्ष प्रदायितम् ध्यात्वा नुसिंहम् देदेशम् हेव विवृतास्यम् त्रिनयनम् लक्ष्म्यालिङ्गित वामाङ्गम् विभूतिभिरुपाश्रितम् चतुर्भुजम् कोमलाङ्गम् स्वर्ण कुन्दर शोभितम् सरोज चोभितो रस्कम् रत्नकेयूरमुद्रितम् भ सन्ताशम् पीत निर्मलवासनम् इन्द्रादि सुर मौलिस्थ स्फुरन् माणिक्य गरुत्मता सविनयम् स्तूयमानम् मुदान्वितम् स्वकृत् कमलसंवासम् कृत्वा तु कवचं पठेत् नृसिंहो मे शिरत् पातु लोक रक्षात्मसम्भवः सर्वकोऽपि स्तम्भवा सह हालम् मे रक्षतु ध्वनिम् नृसिंहो मे दृशौ पातु सोम सूर्याग्निलोचनः स्मृतिम् मे पातुम् मृगरिर्मुनिवर्यस्तु तिप्रियः नासां मे सिंहनासस्तु मुखम् लक्ष्मी मुखप्रियः सर्वविद्याधिपः पातुं नृसिंहो रसनां नमः ना। वक्त्रम् पात्रिन्दुवदनः सदा प्रह्लादवन्दितः नृसिंहः पातु मे कण्ठम् स्कन्धौ भूभरणान्तकृत् दिव्यास्त्रशोधित भुजौ नृसिंहः पातु मे भुजौ करौ मे देव वरदौ नृसिंहः पातु सर्वतः हृदयम् योगि साध्यश्च निवासम् पातु मे हरिः मध्यम् पातु हिरण्याक्ष वक्ष नाभिम् मे पातु नृहरिस्वनाभि ब्रह्म संस्तुतः ब्रह्माण्ड कोटयः यस्यासौ पातु मे कतिं गुह्यं मे पातु गुह्यानाम् मन्त्राणाम् गुह्यरूपधृक् मूढो पातु जानुनी नररूपधृक् जङ्घे पातु धरा हता योऽसौ ऋते सरी सुरराज्य प्रद पातु पादौ मे नृहरीश्वर सहस्रशीर्षा पुरुष पातु मे सर्वशस्तनुम् महोद्रः पूर्वत पातु महावीराग्रजोर्मित महाविष्णुर्दक्षिणे तु महाज्वालस्तु नैरुतौ पश्चिमे पातु सर्वेशो दिशि सर्वतो मुख नृसिंहः पातु वायव्याम् सौम्याम्भूषण विग्रह ईशान्याम् पातु भद्रो मे सर्व मङ्गल दायक संसार भयदः पातु मृत्युर्मृत्युर्नुके सरी इदम् नृसिंह कवचम् प्रह्लादमुख मण्डितम् भक्तिमान्यः पथे नित्यम् सर्व पापैः प्रमुथ्यते पुत्रवान् धनवान् लोके दीर्घायूपजायते कामयते कामम् तं तं प्राप्नोत्य संशयं सर्वत्र जयमाप्नोति सर्वत्र विजयी भवेत् भूम्यन्तरिक्ष दिव्यानाम् विनिवारणं विनिवारणम् परं सम्भूत विशापहरणम् परम् ब्रह्म राक्षस यक्षाणाम् भूर्जे वा तालपत्रे वा कवचम् लिखितम् शुभम् करमूले धृतं येन सिद्धेयुः कर्म सिद्धय ते मनुष्येषु स्वम् स्वमेव जयम् लभेत् एकसन्ध्यम् त्रिसन्ध्यम् वा यः पठेन् नियतो नर सर्वमङ्गल माञ्ज्यम् भुक्तिम् मुक्तिम् च विन्दति द्वात्रिंशति पठे शुद्धात्मनाम् गृणाम् कवचस्यास्य मन्त्रस्य मन्त्रसिद्धिः प्रजायते अनेन मन्त्रराजेन कृत्वा भस्माभिमन्त्रणुम् तिलकम् विन्यसेद्यस्तु तस्य ग्रहभयम् हरे त्रिवारम् जपमानस्तु दत्तम् वार्यभिमन्त्र च प्राशयेत्यो नरो मन्त्रम् नृसिंह ध्यानमाचरेत् तस्य रोगः प्रणश्यन्ति ये च शुभुक्षिसम्भवाः किमत्र नोक्तेन नृसिंहसदृशो भवेत् मनसा चिन्तितम् यत्तु स गर्जन्तम् गर्जयन्तम् निजम् जपटलम् स्फोटयन्तम् हतन्तम् रूप्यन्तम् तापयन्तम् दिवि भुविदितिजम् क्षेपयन्तं क्षिपन्तं क्रन्दन्तम् रोषयन्तं दिशि दिशि सततम् संहरन्तं भरन्तम् भीक्षन्तम् पूर्णयन्तम् शरणिकरशतैर्दिव्य सिंहम् नमामि इति श्रीब्रह्माण्ड प्रह्लादोक्तम् श्रीयुसिंहकवचम्